श्रीगुरुभ्यो नमः। हरिः श्रियकान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। भाजसा पृथुना शोषुचानः शोषुचानो बाधस्व द्विषः द्विषो रक्षसः रक्षसो अमीवाः अमीवा इत्यमीवाः शर्मणो बृहतः शर्मण इति सुशर्मणः शर्मणि शर्मणि स्यामग्नेः अग्नेरहं सुहवस्य सुहवस्य प्रणीतौ सुहवस्येति सुहवस्य प्रणीताविति प्रणीतौ आपोहि ज्येष्ठमयो भुवः यो भुवस्ताः यो भुव इति मयः भुवः नः ऊर्जे ऊर्जे दधातन धातनेति दधातन हेरणाय चक्षसे चक्षस इति चक्षसे यो वः शिवतमः शिवतमो रसः शिवतम इति शिवतमः रसस्तस्य तस्य भाजयत भाजयतेह इहनः इति नः उशतीरिव मातरः मातर इति मातरः तस्मा अरङ्गमाम गमामवः ओ यस्य क्षयाय क्षयाय जिन्वथ जिन्वथेति जिन्वथ आपो जनयथ जनयथा च इति नः यत्रः संसृज्य संसृज्य पृथिवी संसृज्येति संसृज्य पृथिवीं भूमिं भूमिं च ज्योतिषा ज्योतिषा सह सहेति सह सुजातं जातवेदसं सुजातमिति सुजातं जातवेदसमग्निं जातवेदसमिति जातवेदसम् अग्निं वैश्वानरं वैश्वानरं विभुं विभुमिति विभुम् अयक्ष्मायत्वा वासं सर्वं सृजामि सृजामि प्रजाभ्यः प्रजाभ्यरिति प्रजाभ्यः विश्वे त्वा देवाः देवा वैश्वानराः वैश्वानराः सर्वं सृजन्तु सृजन्त्वानुष्टुभेन अनुष्टुभेन छन्दसा अनुष्टुभेनेत्यानुष्टुभेन छन्दसाङ्गिरस्वत् अंगिरस्वदित्यङ्गिरस्वत् रुद्राः संभृत्य संभृत्य पृथिवी संभृत्येति संभृत्य पृथिवीं बृहत् बृहज्योतिः ज्योतिः सनिधिरे धीर इति धीरे तेषां भानुः भानुरजस्रः अजस्रजित् शुक्रः शुक्रो देवेषु देवेषु रोचते रोचत इति रोचते संसृष्टां वसुभिः संसृष्टामिति संसृष्टां वसुभिरुद्रैः वसुभिरिति वसुभिः रुद्रैर्धीरैः धीरैः कर्मण्यामृतं मृदमिति मृदं हस्ताभ्यां मृद्वीं कृत्वा
वासिनी वाली वाली करोतु तामिधिता वाली सुखपर्दा सुकुरीरा पर्देति सुखपर्दा कुरीरा स्वौपशा कुरीरेति सुकुरीरा औपशेति औपशा तुभ्यमदिते महे दधातु हस्तयोरिति हस्तयोः करोतु शक्त्या बाहुभ्यामदितिः बाहुभ्यामिति बाहुभ्यादिर्धिया माता पुत्रम् यथा यथोपस्थे उपस्थयत्युपस्थे अग्निम् बिभर्तु गर्भे गर्भास्य शिरः यज्ञस्य पदे स्थः इति पदे स्थगिति स्थः कृण्वन्तु गायत्रेण छन्दसा अंगिरस्वद्पृथिवी असि रुद्रास्त्वा कृण्वन्तु त्रैष्टुभेन छन्दसा अंगिरस्वदन्तरिक्षमसि अस्यादित्यास्त्वा कृण्वन्तु जागतेन छन्दसा अंगिरस्वद्योः विश्वे देवाः वैश्वानराः कृण्वन्तु अनुष्टुभेन छन्दसा छन्दसाङ्गिरस्वद्दिशः ध्रुवासि धारयामयि प्रजागुरायः पोषं गौपत्यगुं सुवीर्यगुं सजातान् सुवीर्यमिति सुवीर्यम् जातान् जातानिति स जातान् आदित्यैरास्नासि अस्य दितिः विलम् गृह्णातु पाङ्केन छन्दसाङ्गिरस्वदित्यङ्गिरस्वत् कृत्वा यसा मही मुखा मृण्मयी योनिम् महीमिति मृतमयी योनिमग्नये इत्यग्नये ताम् पुत्रेभ्यः अयच्छददितिः श्रपयानिति असवस्त्वा धूपयन्तु गायत्रेण छन्दसाङ्गिरस्वद्रुद्रास्त्वा धूपयन्तु त्रैष्टुभेन छन्दसा
छन्दसा छन्दसाङ्गिरस्वत् गिरस्वदादित्याः आदित्यास्त्वा साधूपयन्तु धूपयन्तु जागतेन जागतेन छन्दसा छन्दसाङ्गिरस्वत् गिरस्वद्विश्वे विश्वे त्वा देवाः देवा वैश्वानराः विश्वानरा धूपयन्तु धूपयन्त्वानुष्टुभेन अनुष्टुभेन छन्दसा अनुष्टुभेनेत्यानुस्तुभेन छन्दसाङ्गिरस्वत् गिरस्वदिन्द्रः इन्द्रस्त्वा धूपयतु धूपयत्वङ्गिरस्वत् अङ्गिरस्वद्विष्णुः विष्णुस्त्वा धूपयतु धूपयत्वङ्गिरस्वत् अङ्गिरस्वद्वरुणः वरुणस्त्वा धूपयतु धूपयत्वङ्गिरस्वत् अङ्गिरस्वददितिः अदितिस्त्वा देवी देवी विश्वदेव्यावती विश्वदेव्यावती पृथिव्याः विश्वदेव्यावतीति विश्वदेव्यावती पृथिव्याः सधस्थे गिरस्वत् सधस्थदिति सधस्थे गिरस्वद्घनतु घनत्ववट देवानां त्वा पत्नीः पत्नीर्देवी देवीर्विश्वदेव्यावती विश्वदेव्यावतीः पृथिव्याः विश्वदेव्यावतीरिति विश्वदेव्यावती पृथिव्याः सधस्थे गिरस्वत् सधस्थ इति सधस्थे गिरस्वद्दधतु दधतु खे धिषणाः धिषणास्त्वा देवीर्विश्वदेव्यावतीः विश्वदेव्यावतीः पृथिव्याः विश्वदेव्यावतीरिति विश्वदेव्यावतीः पृथिव्याः सधस्थे सधस्थेङ्गिरस्वत् सधस्थ इति सधस्थे अङ्गिरस्वदभिन्धता मुखे स्वा देवी देवीर्विश्वदेव्यावतीः विश्वदेव्यावतीः पृथिव्याः विश्वदेव्यावतीरिति विश्वदेव्यावतीः पृथिव्याः सधस्थे सधस्थेङ्गिरस्वत् सधस्थ इति सधस्थे अङ्गिरस्वच्छ्रपयन्तु श्रवयन्तु खे वरोत्रयः त्रयोजनयः जनयस्त्वा देवी देवीर्विश्वदेव्यावतीः विश्वदेव्यावतीः पृथिव्याः विश्वदेव्यावतीरिति विश्वदेव्यावतीः पृथिव्याः सधस्थे सधस्थेङ्गिरस्वत् सधस्थ इति सधस्थे अङ्गिरस्वत्पचन्तु पचन्तु खे भगित्युखे प्रीता मुखाम् पच जैषा येषामा भेजी भेरीति भेदी एतान्ते परिददामि स्वाम्यभित्यै अभित्यागित्यभित्यै इमां महिना महिनादिवम् इमं मित्रः बभूव बभूव सप्रथाः प्रथा इति सप्रथाः श्रवसा श्रवसा पृथिवी पृथिवीमिति पृथिवी इन्द्रस्य दर्शनी धृतः
धृतश्रवः ऋषणी धृत इति चर्षणि धृतः श्रवो देवस्य देवस्य सानसिम् सानसिमिति सानसिम् युम्नम् चित्रश्रवस्तमम् चित्रश्रवस्तममिति चित्रश्रवः तमम् देवस्त्वा सविता सवितोत् उद्वपतो सुपाणिः सुपाणिस्वङ्गुरिः पाणिरिति सुपाणिः स्वङ्गुरिरिति सु अङ्गुरिः बाहुरुत बाहुरिति सु बाहुः शक्त्या शक्त्येति शक्त्या पद्यमाना पृथिवी पृथिव्याशाः आशादिशः प्रणेति प्रण तिष्ठ बृहति बृहती भव भवोर्ध्वा ऊर्ध्वा तिष्ठ ध्रुवा ध्रुवा त्वम् त्वमिति त्वम् वसवस्त्वा छन्दन्तु छन्दन्तु गायत्रेण गायत्रेण छन्दसा छन्दसाङ्गिरस्वत् गिरस्वद्रुद्राः रुद्रास्त्वा छन्दन्तो छन्दन्तु त्रैष्टुभेन त्रैष्टुभेन छन्दसा छन्दसाङ्गिरस्वत् गिरस्वदादित्याः छन्दन्तु छन्दन्तु जागतेन जागतेन छन्दसा छन्दसाङ्गिरस्वत् गिरस्वद्विश्वे विश्वे त्वा देवाः देवा वैश्वानराः वैश्वानरा छन्दन्तो छन्दन्त्वानुष्टुभेन अनुष्टुभेन छन्दसा अनुष्टुभेनेत्यानुस्तुभेन छन्दसाङ्गिरस्वत् गिरस्वदित्यङ्गिरस्वत् समास्त्वा आग्ने अग्नऋतवः नमो वर्धयन्तु वर्धयन्तु संवत्सराः संवत्सरा ऋषयः संवत्सरा इति संवत्सराः ऋषयो यानि यानि सत्या सत्येति सत्या दिव्येन दिव्येन दीदिः दीदिः रोचनेन रोचनेन विश्वाः विश्वा भाहि पाहि प्रदिशः दिशः पृथिव्याः प्रदिश इति प्रदिशः पृथिव्या इति पृथिव्याः सञ्च वेद्यस्व युध्यस्वाग्रे हे प्रच प्रबोधय बोधयैनम् उच्च तिष्ठमहते हरे सौभगाय सौभगायेति सौभगाय च चरिषत् उपसत्ता सत्तादे सत्तेत्युपसत्ता ते अग्ने अग्ने ब्रह्माणः ब्रह्माणस्ते यशसः यशसः सन्तो मान्ये मान्ये अन्य इत्यन्ये मामग्ने अन्ये वृणते वृणते ब्राह्मणाः ब्राह्मणा इमे इमे शिवः शिवो अग्ने अग्ने संवरणे संवरणे भव संवरण इति संवरणे भवानः इति नः रत्नः नः सपत्नहेति सपत्नः अभिमातिजित् अभिमातिजिच्च अभिमातिजिदित्यभिमाति जित् तस्वे गये गये जागृहि जागृह्य प्रयुच्छन् अप्रयुच्छन्नित्यप्रयुच्छन् इहैव देवाग्ने अधिधारय धारया रयिम् रयिम् मा त्वा वाणी
क्रन्न पूर्वचितः पूर्वचितो निकारिणः पूर्वचित इति पूर्वचितः कारिण इति निकारिणः सत्रमग्ने सुयमम् सुयममस्तु सुयममिति सूयमम् अस्तु तुभ्यम् उपसत्ता उपसत्ता वर्धता सत्तेत्युपसत्ता वर्धतान्ते अनिष्कृतः अनिष्कृत इत्यनिष्कृतः चन्द्रेणाग्ने अग्ने स्वायुः स्वायुरिति सो आयुः प्रभस्व भस्वमित्रेण चन्द्रेणाग्ने अग्ने मित्रधेये प्रधेये यतस्व प्रधेय इति मित्रधेये तस्वेति यतस्व जातानां मध्यमस्थाः जातानामिति स जातानां मध्यमस्था येधि मध्यमस्था इति मध्यमस्था येधिराज्ञा राज्ञामग्ने अग्ने विहव्यः हव्यो दीदिः विहव्य इति विहव्यः दीदिः विहेतिह निहः निहो अदि अतिश्रिधः श्रिधोति अद्यचित्तिम् अचित्तिमदि अद्यरादिम् अरातिमग्ने इत्यग्ने स्वाहि यज्ञे अग्ने दुरिता दुरिता सहस्व दुरितेति दुः इता सहस्वाथ तथास्मभ्यम् अस्मभ्यगौ सह वीरा अस्मभ्यमित्यस्मभ्यम् सह वीरागुम् रयिम् सह वीरामिति सह वीरा इन्दाः इति दाः दृश्यो जातवेदाः दृश्य इत्यनादृश्यः जातवेदा अनिष्कृतः जातवेदा इति जातवेदाः अनिष्कृतो विराट् विराडग्ने विराटिति विराट् अग्ने क्षत्रभृत् क्षत्रभृद्दीदिः क्षत्रभृदिति क्षत्रभृत् दीदिः इहेतिह स्वा आशाः आशाः प्रमुञ्चन् मुञ्चन्मानुषीः मुञ्चन्निति प्रमुञ्चन् मानुषीर्भियः धियः शिवाभिः शिवाभिरद्य अद्य परिपाहि पाहिनः वृधे वृध इति वृधे बृहस्पते सवितः सवितर्बोधय बोधयैनम् येन पुंसगुंसितम् सगुंसितम् चित् सगुंसितमिति संसितम् चित्सन्तरा सन्तरागुंसम् सन्तरामिति सगुंसिषाधि शाधीति शिशाधि अर्थयैनम् येनम् महते महते सौभगाय भगाय विश्वे विश्वयेन येन मनो अनुमदन्तो सन्तु देवाः देवा इति देवाः मुत्रभूयादथ मुत्र भूयादित्यमुत्र भूयात् यद् यद्यमस्य यमस्य बृहस्पते बृहस्पते अभिषस्ते अभिषस्तेरमुञ्चः अभिषस्तेरित्यभिषस्ते मुञ्च इत्यमुञ्चः प्रत्योहता हतामश्विना अश्विना मृत्युम् मृत्युमस्मात् अस्माद्देवानाम् देवानामग्ने अग्ने भिषजाः भिषजा शचीभिः शचीभिरिति शचीभिः उद्वयम् नयन्तमसः सस्परि परिपश्यन्तः पश्यन्तो ज्योतिः
ज्योतिरुत्तरम् उत्तरमित्युत्तरम् देवम् देवत्रा देवत्रा सूर्यम् देवत्रेति देवत्रा सूर्यमगन्मज्योतिः ज्योतिरुत्तमम् उत्तममित्युत्तमम् ऊर्ध्वा अस्य समिधः समिधो भवन्ति समिध इति समिधः भवन्त्यूर्ध्वा ऊर्ध्वा शुक्रा शोचीजुंषी शोचिगुष्यग्नेः अग्नेरित्यग्नेः द्युमत्तमा सुप्रतीकस्य तमेति द्युमत्तमा सुप्रतीकस्य सूनोः प्रतीकस्येति सुप्रतीकस्य सूनोरिति सूनोः तनो न पादसुरः तनो न पादिति तनो न पाद सुरो विश्ववेदाः विश्ववेदा देवः विश्ववेदा इति विश्ववेदाः देवो देवेषु देवेषु देवः देव इति देवः अथ आनक्ति मध्वा मध्वा घृतेन घृतेनेति घृतेन मध्वा यज्ञम् यज्ञन्नक्षसे रक्षसे प्रीणानः प्रीणानो न राशगुंसः राशगुंसो अग्ने न इत्यग्ने सुहृद्देवः इति सुहृद् देवः सविता विश्ववारः विश्ववार इति विश्ववारः छायम् अयमेति एति शवसा शवसा घृतेन दानः क्रीडानो वह्निः बन्धिर्नमसा नमसेति नमसा अग्निस्रुचः शुचो अध्वरेषु धरेषु प्रयत्सु प्रयत्स्विति प्रयत्सु सयक्षत् यक्षदस्य महिमानम् हिमानमग्नेः अग्ने सह मन्द्रासु मन्द्रासु प्रयसः प्रयसरिति प्रयसः वसुश्चे तिष्ठः तिष्ठो वसुधातमः वसुधातमश्च वसुधातमगिति वसुधातमः चेति च वारो देवीः देवीरनो अन्वस्य स्य विश्वे व्रता व्रता ददन्ते अग्नेः अग्नेरित्यग्नेः सौधाम्ना व्यचस इत्युरोव्यचसः पत्यमानाः पत्यमाना इति पत्यमानाः ते अस्य इति ते योषणे योषणे दिव्ये योषणे इति योषणे दिव्येन दिव्ये इति दिव्ये योनौ योनावुषासानक्ता उषासानक्तेत्युषासानक्ताः यज्ञम् यज्ञमवता मध्वरम् अध्वरन्नः विधिनः दैव्याहोतारौ ऊर्ध्वम् ऊर्ध्वमध्वरम् अध्वरन्नः भोग्नेः जिह्वा जिह्वामभिगृणीतम् गृणीतमिति गृणीतम् नुतन्नः स्विष्टिम् सृष्टिमिति सुइष्टिम् तिस्रो देवी देवीर्बर्हिः बर्हिरा विरगं सदन्तो द्विडा क्रीडा सरस्वती सरस्वती भारती भारतीति भारती मही मायेति गृणानाम् स्तुलीपम् दीपमद्भुतम् अद्भुतम् पुरुक्षो क्षुत्वष्टा दृष्टा सुवीरम् सुवीरमिति सुवीरम् नायस्पोषम् कोशम् विष्यतो वीर्यतुनाभिम्
नाभिमस्मे अस्मे इत्यस्मे वनस्पतेव अवसृज सुदारराणः प्राणस्मना देवेषु देवेष्विरि देवेषु अग्निर्हव्यम् हव्यगुं शमिता शमिता सूदयाति सूदयातीति सूदयाति अग्ने स्वाहा स्वाहा कृणुहि जातवेदः जातवेद इन्द्राय जातवेद इति जातवेदः इन्द्राय हव्यम् हव्यमिति हव्यम् विश्वे देवाः देवा हविः हविरिदम् इदञ्जुषन्तामिति दुषन्ता हिरण्यगर्भः सम् हिरण्यगर्भ इति हिरण्यगर्भः समवर्तत वर्तताग्रे अग्रे भूतस्य जातः जातः पतिः पतिरेकः एक आसीत् आसीदित्यासीत् सदाधार आधार पृथिवी पृथिवीन्द्या मुते कस्मै देवाय हविषा विधेम विधेमेति विधेम प्राणतः प्राणतो निमिषतः प्राणत इति प्राणतः निमिषतो महित्वा निषत इति निमिषतः महित्वैकः महित्वेति महित्वा एक इद्राजा राजा जगतः जगतो बभूव भूवेति बभूव ईशे ईशे अस्य द्विपदः चतुष्पदः द्विपद इति द्विपदः चतुष्पदः कस्मै चतुष्पद इति चतुः पदः कस्मै देवाय देवाय हविषा विधेम विधेमेति विधेम आत्मदाः आत्मदा बलदाः आत्मदा इत्यात्मदाः बलदायस्य बलदा इति बलदाः यस्य विश्वे विश्व उपासते उपासते प्रशिषम् उपासत इत्युपासते प्रशिषं यस्य प्रशिषमिति प्रशिषम् यस्य देवाः देवा इति देवाः यस्य छाया छायामृतम् अमृतं यस्य यस्य मृत्युः मृत्युः कस्मै तस्मै देवाय देवाय हविषा हविषा विधेम विधेमेति विधेम यस्येमे इमे हिमवन्तः हिमवन्तो महित्वा हिमवन्त इति हिमवन्तः महित्वा यस्य महित्वेति महित्वा यस्य समुद्रम् समुद्रगो रसयाः रसया सह आहुः आहुरित्याहुः यस्येमाः प्रदिशः प्रदिशो यस्य प्रदिश इति प्रदिशः यस्य बाहू बाहू कस्मै बाहू इति बाहू कस्मै देवाय देवाय हविषा हविषा विधेम विधेमेति विधेम क्रन्दसि क्रन्दसि अवसा क्रन्दसि इति क्रन्दसि अवसातस्तभाने स्तभाने अभ्यैक्षेताम् स्तभाने इति तस्तभाने अभ्यैक्षेताम् मनसा ऐक्षेतामित्यभिऐक्षेताम् मनसा रेजमाने रेजमाने इति रेजमाने
यजमाने अधिसूरः उदितौ उदितौ व्येति विद्युत् इतौ वेति कस्मै येति दिवि येति तस्मै देवाय देवाय हविषा हविषा विधेम धेमेति विधेम येन द्यौः रुद्रा उग्रा पृथिवी च दृढे येन दृढे इति दृढे सुवः सुवस्तभितम् येन येन नाकः नाग इति नागः यो अन्तरिक्षे अन्तरिक्षे रजसः रजसो विमानः विमानः कस्मै विमान इति विमानः तस्मै देवाय देवाय हविषा हविषा विधेम विधेमेति विधेम आपोह आयत् यन्महतीः महतीर्विश्वम् विश्वमायन् आयन् दक्षम् दक्षन् दधानाः प्रधाना जनयन्ति जनयन्तीरग्निम् अग्निमित्यग्निम् ततो देवानाम् देवानाग्निः निरवर्तत वर्ततासुः असुरेकः एकः कस्मै तस्मै देवाय देवाय हविषा हविषा विधेम विधेमेति विधेम कश्चित् चिदापः आपो महिना विना पर्यपश्यत् पर्यपश्यद्दक्षम् पर्यपश्यदिति परि अपश्यत् दक्षम् दधानाः दधाना जनयन्ति जनयन्तीरग्निम् अग्निमित्यग्निम् यो देवेषु देवेष्वधिदेवः देव एकः एक आसीत् आसीत् कस्मै तस्मै देवाय देवाय हविषा हविषा विधेम विधेमेति विधेम संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 यजुर्भिः सविता स्तोमैः इन्द्र उक्थामदैः मित्रावरुणा भाषिषा अंगिरसोधिष्ण्यैरग्निभिः मरुतः सदोहविर्धानाभ्याम् आपः प्रोक्षणीभिः ओषधयो बर्हिषाः अदितिर्वेद्याः सोमो दीक्षयाः त्वष्टेध्वेन विष्णुर्यज्ञेन वसव आज्येन आदित्या दक्षिणाभिः विश्वे देवा ऊर्जा पूषा स्वगाकारेण बृहस्पतिः पुरोधया प्रजापतिरुद्गीथेन अन्तरिक्षम् पवित्रेण वायुः पात्रैः अहग्श्रद्धया सेनेन्द्रस्य धेना बृहस्पतेः पथ्या पूष्णः वाग्वायोः दीक्षा सोमस्य पृथिव्यग्नेः वसूनां गायत्री रुद्राणां त्रिष्टुके आदित्यानां जगति
विष्णोरनुष्टुक् वरुणस्य विराट् यज्ञस्य पङ्क्तिः प्रजापतेरनुमतिः मित्रस्य श्रद्धा सवितुः प्रसूतिः सूर्यस्य मरीचिः चन्द्रमसो रोहिणी ऋषीणामरुन्धती पर्जन्यस्य विद्युत् चतस्रो दिशः चतस्रो वान्तरदिशाः अहश्च रात्रिश्च कृषिश्च वृष्टिश्च त्रिषिश्चापचितिश्च आवश्चौषधयश्च ऊर्ध्वसोनृता च देवानां पत्नयः संयोगीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 श्रियकान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ॐ Now